नमः, पादौ पूजयामि, एकदन्ताय नमः, मुलुकौ पूजयामि, विघ्नराजां पूजयामि, कामाक्षीं नमः, भुजङ्गे पूजयामि, अपुवाहने नमः, गुरु पूजयामि, हेराम्बां हरिं पूजयामि, लम्बोदरां उदरं पूजयामि, गणनाथाय नमः उदरं पूजयामि, शूलकण्ठं कण्ठं पूजयामि, पाशहस्तां हस्तं पूजयामि, गणपताय नमः पूजयामि, विघ्नराजां पूजयामि, शूलपटलं पूजयामि, पार्थेन्द्रनाथं पूजयामि, सर्वेश्वरं सर्वं पूजयामि, श्रीगणाधिपताय नमः सर्वं पूजयामि। एकादशी पूजा पत्र पूजा आरंभः। ओम श्री महावीर ओम गजाननाय नमः। विघ्नेश्वर वक्रतुंड महाकाय कोशसमप्रभा सर्वका सर्वदा। ओम महारुद्र नमस्ते उमासुता नमस्ते सुमुखाय नमः। मासीपत्रं पूजयामि। ओम गणाधिपताय नमः पत्रं पूजयामि। ओम उमापुत्राय नमः पत्रं पूजयामि। ओम गजाननाय नमः बुद्धपत्रं पूजयामि। ओम हरसुरे नमः पत्रं पूजयामि। ओम लंबोदराय नमः पत्रं पूजयामि। ओम घागजाय नमः पत्रं पूजयामि। ओम अग्रगण्य पत्रं पूजयामि। ओम एकादश पत्रं पूजयामि। ओम विकटाय नमः पत्रं पूजयामि। ओम बिंदंताय विष्णुपत्रं पूजयामि। ओम वटवे नमः पत्रं पूजयामि। ओम सर्वेश नमः देवता पत्रं पूजयामि। ओम भारतंद्र नमः पत्रं पूजयामि। ओम हेराम चंद्र पत्रं पूजयामि। ओम सुरपटन पत्रं पूजयामि। ओम स्वयमेव गणपति गणपति पत्रं पूजयामि। ओम विभोक्ताय नमः शनि पत्रं पूजयामि। ओम विनायकाय नमः शुक्र पत्रं पूजयामि। ओम सुरसेताय नमः अर्घ पत्रं पूजयामि। ओम कपिलाय नमः पत्रं पूजयामि। ओम गणेशाय पत्रं पूजयामि। ओम श्री एकादशी पत्र पूजा संपूर्णम्। ओम श्री महादेव विघ्नेश्वर नमस्ते उमासुताईश्वर पुत्र कुमार गुरुवे नमस्ते अय्यप्पसोदर नमोस्तुते। ओम गजाननाय नमः। ओम गणाध्यक्षाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम धर्मरथाय नमः। ओम द्विमुखाय नमः। ओम प्रमुखाय नमः। ओम सुमुखाय नमः। ओम कृतिने नमः। ओम सुप्रदीपाय नमः। ओम सुकृते नमः। ओम सुराध्यक्षाय नमः। ओम स्वर्गाय नमः। महागणपते नमः। मान्याय नमः। महाकालाय नमः। महाबलाय नमः। ओम हेराम्बाय नमः। ओम लंबचंद्राय नमः। लंबकर्णाय नमः। ओम हयग्रीवाय नमः। ओम महोदराय नमः। ओम महोत्कटाय नमः। ओम महावीराय नमः। ओम मंत्रिणे नमः। मंगलस्वरूपाय नमः। ओम प्रमथाय नमः। ओम प्रथमाय नमः। ओम प्राज्ञाय नमः। ओम विष्णुकर्मणे नमः। ओम विघ्नहर्त्रे नमः। ओम विश्वनेत्रे नमः। ओम विराटपते नमः। ओम श्रीपते नमः। ओम शृंगाराय नमः। ओम हास्यवस्त्राय नमः। ओम शिवप्रियाय नमः। ओम श्रीकृताय नमः। ओम शाश्वताय नमः। ओम बलाय नमः। ओम बलवत्ताय नमः। ओम भवत्पूजाय नमः। ओम परापुरुषाय नमः। ओम पुष्पे नमः। ओम पुष्पलक्षी वर्णे नमः। ओम अग्रगण्ये नमः। अग्रपूजाय नमः। अग्रगामिने नमः। ओम मंत्रकृते नमः। ओम चामिप्रभाय नमः। ओम सर्वकर्ते नमः। ओम सर्वनेत्रे नमः। ओम संयुक्ताय नमः। ओम सरस्वती नमः। ओम पंचास्ताय नमः। ओम पार्वताय नमः। प्रभवे नमः। ओम कुमारवे नमः। अक्षोभ्यो नमः। ओम सूर्यात्मने नमः। ओम प्रमोदाय नमः। ओम मोदकप्रियाय नमः। ओम कांतिमते नमः। ज्योतिमते नमः। ओम कामे नमः। ओम पवित्रमते नमः। ओम ब्रह्मचारिणे नमः। ओम ब्रह्मरूपिणे नमः। ओम विद्यापते नमः। ओम विष्णवे नमः। ओम विष्णुप्रियाय नमः। ओम भक्तिविद्याय नमः। ओम चित्रमदाय नमः। ओम अश्वकाय नमः। ओम जायने नमः। ओम लक्ष्मीकेन्द्रस्थिताय नमः। ओम गणासुताय नमः। ओम गणाधीशाय नमः। ओम गंभीराय नमः। मोटवे नमः। अमित्रप्रदाय नमः। ओम ज्योतिषे नमः। ओम भक्तिराय नमः। ओम भवप्रदाय नमः। ओम मंगलप्रदाय नमः। अव्यक्ताय नमः। ओम पराक्रमाय नमः। सत्यसत्यनाय नमः। ओम सख्ये नमः। ओम सर्वसामय नमः। ओम महेशाय नमः। ओम दिव्याय नमः। ओम मुक्तिनेत्राय नमः। ओम समस्तदेवताय नमः। ओम श्रेष्ठाय नमः। ओम सुरताय नमः। चतुर्थाय नमः। विघातकाय नमः। ओम विश्वभूते दृश्य नमः। ओम विश्वरक्षाकृते नमः। ओम कल्याणकराय नमः। ओम मनोप्रवेशाय नमः। कल्याणकराय नमः। मनोप्रवेशाय नमः। ओम अपराधप्रदाय नमः। ओम समस्त देवताधाराय नमः। ओम सर्वेश्वराय नमः। ओम महाचित्रप्रभे नमः। ओम विघ्नेश्वराय नमः। ओम श्री सिद्धिगुरु समेत वरदिनाथ स्वामी नमः। अष्टोदशतनाम संपूर्णం। యక్షా ముద్రాం పుస్తకం శంఖచక్రే అంటే విఘ్నేశ్వరుని కనపడతట్లు పెట్టండి. ఆయన కథ వింటాడు ఇప్పుడు. దత్తాత్రేయం మహావీరుడు అందరూ వినండి. దత్తాత్రేయం మహావంద్యం యోగముద్రాయతం అవధూత స్వరూపిణం వ్యాసాయేశ్వరూపాయ వ్యాసరూపాయ విష్ణవే నమో బ్రహ్మణే వాసిష్ఠాయ నమో నమః. నిదానంగా నీళ్ళు చెప్పు కదా, అందరూ శ్రద్ధ పెట్టాలన్నారు.